योगितः पूर्वो यो देवेभ्यो दातः नमो रुधाय ब्राह्मये रुचिरं कामं जनयन्तः देवा अग्रे तदब्रुवन् यस्मैवं ब्राह्मणो विद्यात् तस्य देव असन्मसे क्लेशते लक्ष्मी च पत्न्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् असि नव्यातम् इष्टम् मनिषाण अहम् मनिषाण सर्वम् मनिषाण सहस्रशीर्षम् देवम् विश्वाक्षम् विश्वसम्भवम् विश्वम् नारायणम् देवमक्षरम् परमम् पदम् विश्वतः परमायणम् विश्वम् नारायणम् हरिम् विश्वदेवेदम् पुरुषस्तद्विश्वमुपजीवति हरिम् विश्वस्यात्मेश्वरकुम् शाश्वतकुम् शिवमच्युतम् नारायणम् महाज्ञेयम् विश्वात्मानम् परायणम् नारायणपरो योगिरात्मा नारायणपरः नारायणपरो दुर्वजत्वम् नारायणपरः नारायणपरो ज्ञानाज्ञानम् नारायणपरः यश्च किञ्चित् जगत् सर्वम् दृश्यते श्रूयते विव अन्तर्बहिश्च तत्सर्वम् व्याप्य नारायणस्थितः आनन्दमव्ययम् कविदुम् समुद्रेन्द्रम् विश्वसम्भवम् पद्मघोषप्रतीकाशकम् हृदयम् ्याभिधस्याभ्यामुपरि तिष्ठति ज्वालमालाकुलम् बाजी विश्वस्यायतनम् वहते सन्तरकम् शिलाभिस्तुलम् प्रत्याघोषसन्निवम् तस्यान्ते सुशिरकम् सूक्ष्मम् तस्मिन् सर्वम् प्रतिष्ठितम् तस्य मध्ये महालज्ञेर्विश्वासेर्विश्वगोमुखः शोग्रभुग्विभजम् तिष्ठन्नाहारभजरक्कविः।